देवकला रामा अभिरामा शिवनर्तकी चिन्तामणि कल्पलदा जागृति दीनवत्सला कार्तिकी कृत्तिका कृत्या अयोध्या विषमा समा सुमन्द्रा मन्द्रिणी घूर्णा ह्लादिनी क्लेशनाशिनी त्रैलोक्यजननी हृष्टा निर्मांसामलरूपिणी तडाग निम्न जठरा शुष्क मांसास्थि मालिनी अवन्दी मधुरा हृद्या त्रैलोक्य पावनक्षमा व्यक्ता व्यक्ता अनेकमूर्ति शारभि भीमनादिनी क्षेमङ्करी शाङ्करी च सर्वसम्मोहकारिणी ऊर्ध्वतेजस्विनी क्लिन्ना महातेजस्विनी तथा अद्वैता योगिनी पूज्या सुरभि सर्वमङ्गला सर्वप्रियङ्करी भोग्या धनिनी पिशिदाशना भयङ्करी पापहरा निष्कळङ्का वशङ्करी आशा तृष्णा चन्द्रकला निद्राणा वायुवेगिनी सहस्रसूर्यसङ्काशा चन्द्रकोटि समप्रभा निशुम्भ शुभ संहर्त्री रक्तबीज विनाशिनी मधुकैटभ संहर्त्री महिषासुरघातिनी वह्निमण्डल मध्यस्था सर्वसत्त्व प्रतिष्ठिता सर्वाचारवती सर्वदेवकन्या अतिदेवता दक्षकन्या दक्षयज्ञनाशिनी दुर्गतारिणी इज्या पूज्या विभाभूति सत्कीर्तिर्ब्रह्मचारिणी रम्भोरुश्चतुरा रागा जयन्ती वरुणाकुः मनस्विनी देवमाता यशसा ब्रह्मवादिनी सिद्धिदा वृद्धिदा वृद्धिः सर्वाद्या सर्वदायिनी आधाररूपिणी ध्येया मूलाधार निवासिनी आज्ञा प्रज्ञा पूर्णमनाश्चन्द्रमुख्य।